ॐ ध्यायेन्नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवरभीतिहस्तं प्रसन्नं पद्मासनं समंस्तात्स्तुतममरगणैः व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं त्रिशिलघुन्यासः। ॐ अथात्मानगं शिवात्मानगं श्रीरुद्ररूपं ध्यायेत्। शुद्धस्फटिकशङ्काशं त्रिनेत्रं पञ्चवक्त्रकं गङ्गाधरं दशभुजं सर्वाभरणभूषितं नीलग्रीवं शशाङ्गाङ्गं नागयोग्यपवीतिनं व्याघ्रचर्मोत्तरीयं च वरेण्यमभयप्रदं कमण्डलक्षसूत्राणं धारिणं शूलपाणिनं ज्वलन्तं पिङ्गलजटाशिखामुद्धतधारिणम् वृषस्कन्धः समारूढं उमादेहार्दधारिणम् अमृतेनाप्लुतं शान्तं दिव्यभोगसमन्वितं दिग्देवतासमायुक्तं सुरासुरनमस्कृतं नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययम् सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणम् एवं ध्यात्यादियस्मयोक्ततो यजनमार्भेत्। ॐ प्रजनने ब्रह्मा तिष्ठतु, पादयोर्विष्णुस्तिष्ठतु, हस्तयोर्हरस्तिष्ठतु, बाहुरिन्द्रस्तिष्ठतु, जठरे अग्निस्तिष्ठतु, हृदये शिवस्तिष्ठतु, कण्ठे वसवस्तिष्ठन्तु, वक्त्रे सरस्वती तिष्ठतु, नासिकायोर्वायुस्तिष्ठतु, नयनयोश्चन्द्रादित्यो तिष्ठेताम्, कर्णयोरश्विनोत्तिष्ठेताम्, ललाटे रुद्रास्तिष्ठन्तु, मूर्धन्यादित्यास्तिष्ठन्तु, शिरसि महादेवस्तिष्ठतु, शिखायां वामदेवस्तिष्ठतु, पृष्ठे पिनाकी तिष्ठतु, पुरतः शूली तिष्ठतु, पार्श्वयोः शिवशङ्करौ तिष्ठेताम्, सर्वतो वायुस्तिष्ठतु, ततो बहिः सर्वतोऽग्निर्ज्वालामालपरिभृतस्तिष्ठतु, सर्वेष्वङ्गेषु सर्वदेवता यथा स्नानं तिष्ठन्तु, मागं रक्षन्तु, सर्वान् महाजनान् रक्षन्तु। ॐ अग्निर्मे वाचिश्रितः वाग्हृदये हृदयं मयि अहममृतेः अमृतं ब्रह्मणि, वायुर्मे प्राणश्रितः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि। सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अहममृतेः अमृतं ब्रह्मणि, चन्द्रमा मे मनसि श्रितः मनो हृदये हृदयं मयि अहममृतेः अमृतं ब्रह्मणि, दिशो मे श्रोत्रे श्रितः श्रोत्रगं हृदये हृदयं मयि अहममृतेः अमृतं ब्रह्मणि, आपो मे रेतसि श्रितः रेतो हृदये हृदयं मयि अहममृतेः अमृतं ब्रह्मणि, पृथिवी मे शरीरे श्रिता शरीरगं हृदये हृदयं मयि अहममृतेः अमृतं ब्रह्मणि, औषधी वनस्पतयो मे लोम सुषितः लोमानि हृदये हृदयं मयि अहममृतेः अमृतं ब्रह्मणि, इन्द्रो मे बले श्रितः बलगं हृदये हृदयं मयि अहममृतेः अमृतं ब्रह्मणि, पर्जन्यो मे मूर्ध्नि श्रितः मूर्धा हृदये हृदयं मयि अहममृतेः अमृतं ब्रह्मणि, ईशानो मे मन्युश्रितः मन्युर्हृदये हृदयं मयि अहममृतेः अमृतं ब्रह्मणि, आत्मा आत्मानिश्रितः आत्मा हृदये हृदयं मयि अहममृतेः अमृतं ब्रह्मणि, पुनर्मो आत्मा पुनरायुरागात् पुनः प्राण पुनरागतमागात् वैश्वानरो रश्मि बिभ्रद्विधान अन्तस्तिष्ठत्वमृतस्य गोपः।
अस्य श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोरऋषिः अनुष्टुप् छन्दः सङ्कर्षणमूर्तिस्वरूपयोऽसावादित्यः परमपुरुषः स एष रुद्रो देवता नमः शिवायेति बीजं शिवतरायेति शक्तिः महादेवायेति कीलकम् श्रीसाम्ब सदाशिवप्रसादसिद्ध्यर्थे पाठे विनियोगः। ॐ अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः। दर्शपूर्णमासात्मने तर्जनीभ्यां नमः। चतुर्मास्यात्मने मध्यमाभ्यां नमः। निरूढपशुबन्धात्मने अनामिकाभ्यां नमः। ज्योतिष्ठ्यमात्मने कनिष्ठिकाभ्यां नमः। सर्वकृत्वात्मने करतलकरपृष्ठाभ्यां नमः। ॐ अग्निहोत्रात्मने हृदयाय नमः। दर्शपूर्णमासात्मने शिरसे स्वाहा। चतुर्मास्यात्मने शिखायै वषट्। निरूढपशुबन्धात्मने कवचाय हुं। ज्योतिष्ठमात्मने नेत्रत्रयाय भौषट्। सर्वकृत्वात्मने अस्त्राय फट्। भूर्भुवस्वरूमिति दिग्बन्धः। ध्यानम् आपातालनभस्थलान्तभुवनब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः अस्तु काप्लुतमेकमीशमनिशं रुद्रानुवाकाञ्जपन् ध्यायेद्दीप्सितसिद्धये ध्रुवपदं विप्रो विषिञ्चेच्छिवम्। ब्रह्माण्डव्याप्तदेहा भसितहिमरुचा भासमाना भुजङ्गैः कण्ठे कालः कपर्दा कलितशशिकलाश्चन्दकोदण्डहस्ताः त्रयक्षा रुद्राक्षमालः प्रकटितविभवा शम्भवा मूर्तिभेदा रुद्रः श्रीरुद्रसूक्तप्रकटितविभवा न प्रयच्छन्तु सौख्यम्। ॐ श्री गुरुभ्यो नमः। श्री परमगुरुभ्यो नमः। श्री परापरगुरुभ्यो नमः। श्री परमेष्ठिगुरुभ्यो नमः। ओम रिद्धिसिद्धिसहितं गं गणेशाय नमः। श्री उमामहेश्वराभ्यां नमः। श्री सांब सदाशिवाय नमः। श्री गुरुभ्यो नमः। हरिः ओम्। ॐ गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत नः शृण्वन्नुतिभिः सीदसादनम्। ॐ श्रीमहागणपतये नमः। ॐ शं च मे मयश्च मे प्रियं च मेऽनुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सुश्च मे प्रसुश्च मे स्थिरं च मे लयश्च मे घृतं च अमृतं च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे न मित्रं च मे अभयं च मे सुगं च मे शयनं च मे सुषा च मे सुदिनं च मे। ॐ शान्तिः शान्तिः शान्तिः। निधनपतये नमः। निधनपतान्तिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः। सुवर्ण्याय नमः। सुवर्णलिङ्गाय नमः। दिव्याय नमः। दिव्यलिङ्गाय नमः। भवाय नमः। भवलिङ्गाय नमः। शर्वाय नमः। शर्वलिङ्गाय नमः। शिवाय नमः। शिवलिङ्गाय नमः। ज्वलाय नमः। ज्वललिङ्गाय नमः। आत्माय नमः।
आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत् सोमस्य सूर्यस्य सर्वलिङ्गस्थापयति पाणिमन्त्रं पवित्रम् सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमो कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथानाय नमः नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवम् नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः ऋतुगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः सर्वो वै रुद्रस्तस्मै रुद्राय नमो अस्तु पुरुषो वै रुद्रस्सन्महो नमो नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यत् सर्वो येष रुद्रस्तस्मै रुद्राय नमो अस्तु रुद्राय प्रचेतसे मेदुष्टमाय तव्यसे वोचेम शन्तागुं हृदे सर्वो येष रुद्रस्तस्मै रुद्राय नमो अस्तु ध्यानम् आपातालनभस्थलान्तभुवनब्रह्माण्डमाविस्फुरत् ज्योतिः स्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः अस्तु काप्लुतमेकमीशमनिशं रुद्रानुवाकां जपन् ध्यायेद्दीप्सितसिद्धये ध्रुवपदं विप्रो विषिञ्चेच्छिवम् ब्रह्माण्डव्याप्तदेहाभसितहिमरुच भासमाना भुजङ्गैः कण्ठे कालः कपर्दा कलितशशिकलाश्चन्दकोदण्डहस्ताः त्रयक्षा रुद्राक्षमालः प्रणतभयहरः शम्भवा मूर्तिभेदः रुद्राश्रीरुद्रसुक्तप्रकटितविभवा न प्रयच्छन्तु सौख्यम् अथ श्रीरुद्रप्रश्नः श्रीगुरुभ्यो नमः हरिः ओम् ॐ गणानाहं त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नुतिभिः सीदसादनम् ॐ महागणपतये नमः ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यव उत तैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः या तुईषुः शिवतमा शिवं बभूवते धनुः शिवा शरव्या या तपतया न रुद्रमृडय या ते रुद्रशिवा तनूर्घोरा पापकाशिनी तया नस्तनुवा शन्तमया गिरिशन्ताभिचाकशीः यामिषुं गिरिशन्तहस्तविभर्षस्तवे शिवां गिरित्रतां कुरु माहि गुंस्तिः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्या वदामसि यथा नः सर्वमिज्जगदयमक्षगं सुमना सत् अद्य वोचदधिभक्ता प्रथमो दिव्योऽभिषक अहिष्गश्च सर्वाहं जम्भयन्तः सर्वाश्च यतो धान्यः
असूयस्तम्ररुणौ तभभ्रस्सु मङ्गलः ये चेमागं रुद्राभितो दिक्षुश्रिता सहस्रशो वैशाखं हेडयीमहे असूयो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपादृशं दहार्यः उतैनं विश्वभूतानि सदृष्टमृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषेः अथो ये अस्य सत्त्वानहं तेभ्यो करन्नमः प्रमुञ्च धन्वनस्मुभयोरात्रियोर्जां याश्च ते हस्ते शपः परता भगवो वप अवतत्य धनुस्व त्वं सहस्राक्षशतेषु दे निशीर्य शल्यानां मुखा शिवो नः सुमना भव विज्यं धनुः कपर्दिनो विशल्यबाणभागमुत अनेशन्यस्य शुभभुरस्य निषङ्गतिः या ते हेतिर्मिदुष्टमं हस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज नमस्ते यस्वायुधाय नातताय धृष्णवेः उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् दृणक्तु विश्वतः अथो यैषुधिस्तवारे अस्मन्निदेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्विषिमते पथीनां पतये नमो नमो बब्लुषाय दिव्याधिने नानां पतये नमो नमो हरिकेशाय पवितिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तताविनेः क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमः रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षानां पतये नमो नमो भुवन्तये वारिवस्कृधाय औषधीनां पतये नमो नमो ऊर्तिर्घोषाय क्रन्दयते पत्तिनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वानां पतये नमः नमः सहमानाय निव्याधिनीः अव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिनेः स्तेनानां पतये नमो नमो निषङ्गिनाय शुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचरवे परिचरायारण्यानां पतये नमो नमः श्रीकविभ्यो जिगंसद्भ्यो मुष्णुतां पतये नमो नमो श्रीमद्भ्यो नक्त्रञ्चरद्भ्यो प्रकृन्तानां पतये नमो नमो उष्णक्षीणगिरिचराय कुलञ्चानां पतये नमो नमो इषुमद्भ्यो धन्वविभ्यश्च वो नमो नमो आत्मानेभ्यो प्रतिदधानेभ्यश्च वो नमो नमो यच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमो स्वयद्भ्यो विद्वयद्भ्यश्च वो नमो नमो असिनेभ्यो शयनेभ्यश्च वो नमो नमः स्वपद्भ्यो जागृदभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावदभ्यश्च वो नमो नमः सभाभ्यो सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्य विविध्यन्तिभ्यश्च वो नमो नमो गणाभ्यः शृङ्गहतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यो क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रिभ्यो सङ्गृहीतृभ्यश्च वो नमो
नमोस्तक्षद्भ्यो रथकारेभ्यश्च वो नमो नमोः कुललेभ्यो कर्मरेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषदेभ्यश्च वो नमो नमो इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयोभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्यप्तुकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्ठाय च नमो मिदुष्टमाय चेषुमते च नमो हस्वाय च वमनाय च नमो बृहते च वर्षीयसे च नमो वृद्ध्याय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमो आशवे च जिराय च नमः शीघ्रियाय च शिभ्याय च नमः ऊर्म्याय च स्तवस्वन्याय च नमः श्रुतस्याय च दीप्याय च नमो ज्येष्ठ्याय च कनिष्ठ्याय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुध्नियाय च नमः सौम्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमो आशुषेनाय च शुरथाय च नमः शुराय च बबिन्धते च नमो वर्मिने च वरुथिने च नमो विल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दृष्णवे च प्रमृषाय च नमो दुताय च प्रहिताय च नमो निषङ्गिने चेषुधिमते च नमस्तीक्ष्णशवे च युधिने च नमः स्वयुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च निप्याय च नमः शुद्ध्याय च सरस्याय च नमो नाद्याय च वैशन्त्याय च नमः कुप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमो इघ्रियाय च तप्याय च नमो वात्याय च रश्मियाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रबधाय च दुर्बधाय च नमो हन्त्रे च हनियसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्तराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कुल्याय च नमः पर्याय च वर्याय च नमः प्रतरणाय चोत्तरणाय च नमः अतर्याय च लाध्याय च नमः षष्प्याय च फेन्याय च नमः सिकथ्याय च प्रवाह्याय च नमः ईरिण्याय च प्रपथ्याय च नमः कीशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्प्याय च घृण्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च घनरिष्ट्याय च नमो हृदयाय च निवेष्ट्याय च नमः पंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः उर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णशधाय च नमः पगुरमानाय च विघ्नते च नमः खिदते च प्रखिदते च नमो वः किरीकेभ्यो देवानाहृदयेभ्यो नमो वीक्षिन्केभ्यो नमो विचिन्वक्केभ्यो नमो अनिरहतेभ्यो नमो अमिभक्तेभ्यः द्रापे अन्धसस्पते दरिद्रनीलोलोहित येषां कुरुषाणामेषां पशूनां माभेर्मरोम येषां किञ्चनाममत् या ते रुद्र शिवा तनुः शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमा रुद्राय तवसे कपर्दिने क्षयद्भिराय प्रभरामहे मतिम्
यथा नः संस्वद्विष्पदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडा न रुद्रतो न मयस्कृधि क्षयद्विराय नमसा विधेमते यच्छं च यश्च मनुराय चेपिता तदस्यां तव रुद्रौ प्रणीतौ मान महान्तमुत मान अर्भकं मान उक्षन्तमुत मान उक्षितम् मान बधिः पितरं मोत मातरं प्रियमानस्तनुव रुद्ररीरिषः मानस्तोकतनये मान आयुषी मान गोषु मान अश्वेषु रीरिषः विरान्मान रुद्रो भमितो बधिर्विष्मन्तु नमसा विधेमते अरात्यघोग्न उत पुरुषग्ने शयद्विरायसुं नमस्मे ते अस्तु रक्षा च नो अधि च देवबृहदा च नः शर्म यच्च दीर्वराः स्तुहि श्रुतं गर्तसदं युवानं मृगन्न भीमामुपहत्रमुग्रं मृडा जरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनः परिणो रुद्रस्य हेतिर्भृनक्तु परित्वसस्य दुर्मतिरघायः अवस्थिरामघवद्भ्यस्तनुष्वमृडवस्तुकायतनयाय मृडय मिदुष्टमं शिवतमं शिवो नः सुमना भव परमे वृक्षायुध्यं निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि विकरिदविलोहित नमस्ते अस्तु भगवः यस्ते सहस्रहेतयो अन्तस्म्यमिन्यवपन्तु तः सहस्राणि सहस्रदा बाहुभस्तवहेत्यः तासामीशान भगवः पराचिना मुखाकृधि सहस्राणि सहस्रशो ये रुद्रादिभूम्याहं तेषा सहस्रयोजनेव धन्वानि तन्मसि अस्मिन् महत्यर्णवे भवाधि नीलग्रीवः शितिकण्ठः शर्वाधक्षमाचरः नीलग्रीवः शितिकण्ठादीव रुद्रा उपश्रितः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहितः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्येषु विविध्यन्ति पत्रेषु पिबतो जनान् ये पथाङ्पथिरक्षयवैलभ्रीडयव्युदः ये तीर्थानि प्रचरन्ति सृकवन्तो निषङ्गिणः य एतावन्तश्च भूयासश्च दिशो रुद्रावितस्थिरे तेषा सहस्रयोजने अभधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्याङ्गि अन्तरिक्षे ये दिवि येषामन्नं वातो वर्ष मिषावस्तेभ्यो दश प्राचीर्दशो दक्षिणा दश प्रतिचीर्दशोर्दिचिर्दशोर्द्वास्तेभ्यः नमस्ते न मृडयन्तु ते यं दिश्मयश्च नो त्वेष्टि तङ्भो जन्मि दधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात् ओ यो रुद्रौ अग्नौ यो अप्सु यो औषधीषु यो रुद्रौ विश्वा भुवनाविभेष तस्मै रुद्राय नमो अस्तु तमुष्टु हि यस्वीषु सुधन्वाय विश्वस्य क्षयति भेषजस्य यक्षवामहे सोमनसाय रुद्रं नमोभिर्देवामसुरं ध्रुवस्य अयं मे हस्तु भगवान्यं मे भगवत्तरः अयं मे विश्वभेषजोय शिवाभिमर्शनः ये ते सहस्रमयूतं पाशा मृत्युमत्यर्यहन्तवेः तान् यज्ञस्य माया सर्वान् वयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्येनाप्ययस्वव नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ शान्तिः शान्तिः शान्तिः।